नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। फणिपति फणात्कृति सतं शिवं भूयो भूयः प्रथम नटनाट्यं दिशतु वः। संस्कृत सौर्यम इति नामधेये आमुखपटले इदानीं जे समुपस्थिताः सन्ति विद्वांसः, जिज्ञासवः, काव्यधुरीणाः, शास्त्रमर्मज्ञाः, तेभ्यो सर्वेभ्यो मदीयं हार्दिकम् अभिनन्दनम्। अस्य समूहस्य ये संचालक महाभागाः सन्ति तेभ्यो धन्यवादं वितरन् स्वकीय विषये आगच्छामि। अत्र तदनुकूलं विषयो वर्तते काव्यस्वरूप विमर्शः। प्रायः सर्वे जानन्ति यत् यदा यदा काव्यस्वरूप विषयस्य चिन्तनं भवति तदा तदा मार्गद्वयम् अस्माकं पुरतः समुपस्थितमस्ति। एको मार्गः वर्तते यत् काव्य शरीर दृष्ट्या, काव्य लेखन दृष्ट्या, द्वितीयं काव्यत्व धिया। यदा काव्यत्व धिया काव्य विवेचनं करोमि, काव्यस्य स्वरूपं ज्ञातुम् इच्छामि, तदा आलंकारिकाणां जन्निर्णयः तन्निर्णयेनैव स्वकीय मार्ग निर्धारणं कुर्मो वयम्। तत्पृथक् भवति यत् महाकाव्यं, खंडकाव्यं, गद्यकाव्यं, पद्यकाव्यम् इत्यादि। इदानीं पूर्वं यदा काव्यस्वरूप विषयम् अधिकृत्य वयम् उपस्थिताः स्मः, तदा आचार्याणां यत् कथनमस्ति तेषां कथनानामेव अध्ययनं, विवेचनं, परिज्ञानं। यतोहि विदुषां यत् कर्तव्यं तत् तत्त्वनिरूपणम्। तत्त्वनिरूपणेन यदा काव्यत्वज्ञानं भविष्यति तदा स्वयमेव अग्रे कश्चिदपि गन्तुमर्हति। तदर्थं किं करणीयम् अस्माभिः?
अस्माकं पुरतः प्राचीनाचार्यादारभ्य इदानीं यावत् ये आचार्याः अभवन् तेषां समेषां जनमतं काव्यस्वरूपमधिकृत्य तेषाम् अवलोकनं तत्तत्त्वविवेचनं तदधिग्रहणम् अदधिग्रहणपदेन कि यावत् पर्यन्तं तेषाम् आचार्याणां कथनस्य तात्पर्यम् अङ्गीकृत्य तदनुकूलतत्त्वं तत्त्वग्रहणं न करोमि तावत् पर्यन्तं केवलं पङ्क्तेरध्ययनं भवति, पङ्क्तिग्रहणं भवति, रटनं भवति, परन्तु तत्त्वग्रहणम् आवश्यकं भवति। तदर्थमहं यदि पश्यामि तदा जानन्ति भवन्तः यत् संस्कृतसाहित्ये षट् सम्प्रदायाः प्रवर्तन्ते। समेषां मतं भिन्नं भिन्नं। यदि समेषां मतं भिन्नं भिन्नं तर्हि किं काव्यत्वमपि भिन्नं भिन्नं? यदि काव्यत्वमपि भिन्नं भिन्नं तर्हि तो समस्यायाः आपतनं निश्चितम्। अन्यथा सर्वत्र काव्यत्वं कथं भवितुमर्हति? अतः यदि तेषां समेषाम् आचार्याणां कथनस्य तात्पर्यस्य विवेचनं कुर्मः तदा प्राप्नुमः यत् पङ्क्तिर्भिन्ना समेषां, मार्गो भिन्नः समेषां, परन्तु तत्त्वं सर्वत्र एकमेव। यथा रुचीनां वैचित्र्याद् ऋजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णवैव इति महिम्नस्तोत्रे उक्तं, तथैवात्रापि पश्यामः। वयं केवलं कस्याप्येकस्य पक्षमाधृत्य अन्यस्य मतखण्डने यदि प्रयासं कुर्मः वयं, तर्हि वस्तुतः तन्नोचितम्। यतोहि अस्माकं ये आचार्याः सन्ति ते सर्वे वन्दनीयाः। तैः सर्वैः तत्तत्कालिकविषयम् अभिलक्ष्य, तत्तत्कालिककवीनां रचनाम् अभिलक्ष्य, तत्तत्कालिकसहृदयानां सामाजिकानां हृदयस्य परीक्षणं विधाय स्वकीयमतस्य स्थापना विहिता। अतः सर्वे वन्दनीयाः सन्ति, परन्तु या पृथक्ता दृश्यते तासु पृथक्तासु एकत्वं कथं स्यात् इति अस्माभिः चिन्तनीयम्। इदानीं प्रथमं तावत् अहम् उपस्थापयामि यत् आचार्य भरतस्य पश्चात् यदा काव्यालंकारकर्ता आचार्य भामह समागतः तत्तेन स्पष्टरूपेण उक्तं यत् शब्दार्थौ सहितौ काव्यम्। शब्दार्थौ काव्यम् पश्यन्तु नाम कि यत् शब्दार्थौ काव्यं तेनोक्तं तदेव आचार्य मम्मटेनापि प्रतिपादितमस्ति शब्दार्थौ काव्यम्। विशेषणानां योजनम् अत्र नवीनतया वर्तते, परन्तु शब्दार्थयोः काव्यत्वं शब्दार्थौ काव्यम् इत्यत्र नास्ति काचित् शङ्का। तेनापि उक्तं शब्दार्थौ काव्यम्।
जानन्ति भवन्तः यत् शब्दश्च अर्थश्च यदि क्रियते शब्दार्थौ तत्शब्दार्थयोः पार्थक्यं न भवितुमर्हति। कथं न भवितुमर्हति? कस्यापि वस्तुनः अवबोधाय कश्चित् शब्दः प्रयुक्तो वर्तते। तत्तु वृद्धानां व्यवहारात्, वृद्धानां प्रयोगात्, पौनः पुण्येन दर्शनात्, पौनः पुण्येन प्रयोगात् वयं शिक्षिताः स्मः यत् अस्य वस्तुनः कृते अस्य शब्दस्य प्रयोगो भवति। शब्दः यदि वर्तते तर्हि अर्थः अस्ति एव। अर्थः उभयोर्मध्ये वक्तुं न शक्यते यत् शब्दं विना अर्थः वा अर्थं विना शब्दः। महाकवि कालिदासस्य पंक्तिः सर्वैः स्मर्यते। वाक्तां पंक्तिं सर्वे जानन्ति एव। यद् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। कि वाक् अर्थ इव पार्वती परमेश्वरयोः मेलनमस्ति। हिंदी भाषायां तुलसीदासे आचार्य तुलसीदासेन उक्तं गिरा अर्थ जल बीच सम कहियत भिन्न न भिन्न। तब शब्दस्य अर्थस्य यत् एकीकरणमस्ति, संघटनमस्ति, तत् स्वरूपं यदस्ति अस्माकं पुरतः तत्र वर्तते काव्यता। पश्चात् यदा चिन्तनं भवति तदा शब्दगत ध्वनि पृथक्, अर्थगत ध्वनि पृथक् इत्यादि स्वरूप चिन्तनं भवति। इदानीं विचारयामि यत् शब्दार्थौ काव्यम् इति पूर्वोक्तं तेन। तदनन्तरं ये आचार्याः आगताः तेन क्रमशः तत्र स्वकीयधिया नवीनं विवेचनम् आरब्धम्। तत्रैव अलङ्कारस्य या चर्चा वर्तते, यथा आचार्य पावनेन उक्तं यत् काव्यं ग्राह्यम् अलङ्कारात्। अलङ्कारात् काव्यं ग्राह्यम् एतेन तेषां किं तात्पर्यमस्ति? किम् एते जे उपमा अनुप्रासादयः अलङ्काराः सन्ति, किं त एव अलङ्काराः काव्यत्वम् अर्हन्ति वा न इति यदा चिन्तयामः तदा पश्यन्तु नाम आचार्य भामहेन पूर्वमेव उक्तं यत् रूपकादिमलङ्कारं बाह्यमाचक्षते परे सुपां तिङां च व्युत्पत्तिं वाचां वाञ्छन्त्यलङ्कृतिम्। अर्थात् जे रूपकादयो अलङ्काराः सन्ति ते बाह्यालङ्काराः सन्ति। अथ च या व्युत्पत्तिः वर्तते सा व्युत्पत्तिरेव अलङ्कृति। अर्थात् सा व्युत्पत्तिरेव लोकानां चेतसि कमप्यानन्दं जनयति। परन्तु सा या व्युत्पत्तिः वर्तते सा व्युत्पत्तिः केन प्रकारेण कुत्र कथं योजनीया इति चिन्तनीया भवति। आचार्य वामनस्य यदा विषयं गृह्णामि तदा शब्दति यत् काव्यं ग्राह्यम् अलङ्कारात्। किन्तु अग्रे लिखति द्वितीय सूत्रे
यत सौंदर्यम अलंकार, अर्थात एते जे उपमादयः अनुप्रासादयः अलंकाराः परिगणिताः सन्ति ते तु पृथक् सन्ति। शब्दार्थयोः यत् सौंदर्यम तत् सौंदर्यमस्ति अलंकारः, तस्य सौंदर्यस्य उपादानं कथं स्यात्? तृतीय सूत्रे पुनः लिखितं सदोष गुणहानादानाभ्याम, दोषानाम् अपसारणेन गुणानाम् आधानेन, अर्थात दोषानाम् अपसारणेन दोषो न भवेत्, गुणानाम् आधानेन गुणो भवेत्। तर्हि पश्यतु नाम कि शब्दार्थौ काव्यम् इति पूर्वं निर्धारितम्, सौंदर्यम अलंकारः इत्यत्रागत्य आचार्यो वदति यत् दोष गुण हानादानाभ्याम कि दोषो न भवेत् गुणो भवेत्। आचार्य मम्मटेन लिखितमस्ति तददोषौ शब्दार्थौ सगुणावरणकृति पुनः समेषां संघटनम् अस्ति न वा? समेषां संघटनम् अस्ति। तदनन्तरम् इदानीमहं मूलरूपम् उपस्थापयामि, अग्रे पुनः द्रक्ष्यामि एतेषां तत्त्वम्। तदनन्तरं यदा आत्मविषयिणी चर्चा भवति तद्ध्वनिरात्मा काव्यस्य वा काव्यस्य आत्मा ध्वनिः, रीतिरात्मा काव्यस्य, वक्रोक्तिः काव्ये जीवितम्, औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम् इति भिन्नं भिन्नम् आचार्याणां मतमस्ति। परिभाषां यदि पश्यन्तु नाम तददोषौ शब्दार्थौ सगुणावरणकृति पुनः क्वापि इति आचार्य मम्मटः, वाक्यं रसात्मकं काव्यम् इति आचार्य विश्वनाथः, रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति पंडितराज जगन्नाथः। यद्यपि अन्येप्याचार्याः आगताः सन्ति एतन्मध्ये, परञ्च एतेषां त्रयाणाम् आचार्य मम्मट, आचार्य विश्वनाथ, आचार्य जगन्नाथ, एतेषां मतमवलोक्य सर्वं ज्ञातुमर्हन्ति जनाः यत् एतेषां तात्पर्यं किमस्ति, किं वक्तुमर्हन्ति एते। तो यदि आत्मविषयक चिंतनं करोमि पूर्वं, पूर्वं दृष्टं मया तत् सौंदर्यम अलंकारः। सौंदर्यम नाम न तो उपमालंकारः केवलं, न तो अनुप्रासालंकारः केवलम्, अपितु पद प्रयोगेन पद दर्शनेन सहृदयानां चेतसि आह्लादं जनयितुं यत् तत्त्वं समर्थं तदेव तत्त्वं सौंदर्यम्। जतो हि सौंदर्यं कस्मिन्नपि अंग विशेषे नास्ति, परन्तु सौंदर्यं तत् अंगेभ्यो भिन्नमपि नास्ति। अंगेषु वर्तते परन्तु अंगम नास्ति तत्। यथा आचार्य आनंदवर्धनेन ध्वन्यालोके उक्तं यद् विभाति लावण्यमिवांगनासु। लावण्यं जन्नाः, लावण्यं मुखे वा शरीरे भवति इति सर्वेषाम् अनुभूतिः, परन्तु लावण्यं किं नाम अस्ति तत् अंगुलिग्रहणेन अंगुलिस्पर्शनेन तद् दर्शयितुं न शक्नुमो वयम्। नासिका वर्तते, कर्णौ, अधरः, कपोलः, अक्षि, ललाटं, केशाः इत्यादि, परन्तु यथा नासिका स्प्रष्टुं शक्यते
तथैव लावण्यं स्प्रष्टुं न शक्यते। परन्तु किं लावण्यं नास्ति मुखे? लावण्यम् अस्ति। कुत्र अस्ति? एतेषु अवयवेषु एव अस्ति, परन्तु एभ्यः पृथक् किमपि नावलोक्यते। तत् तात्पर्यमिदं जे शब्दार्थयोः यः सङ्गमः अस्माकं पुरतः उपस्थितः वर्तते, तत्र यत् किमपि लावण्यम् अस्ति तत् कुत्र अस्ति इति चिन्तनेन ध्येयम्। यः चिन्तनशीलः स एव ज्ञातुमर्हति यत् अत्र लावण्यमस्ति नास्ति वा। इस शरीरे मुखे लावण्यम् अस्ति नास्ति वा इति सहृदयः एव चिन्तयितुं शक्यते। सहृदयैः एव चिन्तयितुं शक्यते। जो जनः भावविहीनः अत्यंत कठोरः दारुवत् प्रस्थरवत् वा तत्कृते लावण्यस्य चिन्ता न भवति। तत्कृते केवलं बदलस्य चिन्ता भवति, न तु लावण्यस्य। यतो हि तेषां हृदये आह्लादस्य भावना अस्ति एव नहीं। यावत् पर्यन्तं लोकानां चेतसि सहृदयत्व नाम भावना जागरिता न भवति तावत् पर्यन्तं किन्नाम लावण्यं, किन्नाम सौन्दर्यं, किन्नाम आह्लादकत्वं स्वयमेव ज्ञातुं न अर्हति, अन्यस्य का चर्चा। अतः काव्यरूपं यः शब्दः अस्माकं पुरतः समायाति। महाकवि कालिदासेन रघुवंशः लिखितः, परन्तु अस्माकं पुरतः किमस्ति? अस्माकं पुरतः अस्ति श्लोकः। श्लोके शब्दस्यैव दर्शनं भवति, न तु अर्थस्य। परन्तु तेन शब्देन यदि तस्य शब्दस्य अर्थं जानामि तेन शब्देन तदर्थः अस्माकं चेतसि क्वचित् अनुभूतौ स्वयमेव आयाति। तं वीक्ष्य तत् अर्थं वीक्ष्यैव अस्माकं हृदयं प्रफुल्लितं भवति, नैराश्यं वा गच्छति। शब्दे अर्थः वर्तते इति तु निश्चितम्। तत् अर्थस्य यदि पूर्णतः परिज्ञानं न भवति तर्हि सहृदयानाम् आनन्दानुभूतिर्न जायते। यदि आनन्दानुभूतिर्न जायते तर्हि तस्मिन् वाक्ये वा तस्मिन् पदे काव्यत्वं नास्ति। यतो हि काव्यत्वं नाम आधुनिकैः उक्तं यत् लोकानुरञ्जनं काव्यम्। लोकानुरञ्जनं काव्यं कथम्? एतेन किं ग्रहीतुं शक्यते? आचार्यमुम्मटस्यापि यदि पदस्मरणं स्यात् तर्हि तेनापि लिखितमस्ति, शक्तिः जां विना काव्यं न प्रसरेत, प्रसृतं वा उपहासनीयं स्यात्। उपहासनीयं स्यात् अर्थात् अनुपहासनीयत्वं काव्यत्वं। यस्य वाक्यस्य दर्शनेन, अवलोकनेन, अवबोधेन, ज्ञानेन सहृदयाः तस्य उपहासं न कुर्वन्तु। उपहासं ते कदा न करिष्यन्ति? यदा तेषां हार्दिकं मनोरञ्जनं भविष्यति, यदा ते तत्त्वज्ञानं करिष्यन्ति। यदि तत्त्वानाम् उपस्थितिः तत्र वर्तते तर्हि सहृदयाः तस्योपहासं न करिष्यन्ति, तत्प्रति वन्दनं विधास्यन्ति। यदि तत्र किमपि नास्ति, केवलं शब्ददर्शनमस्ति, तर्हि ते उपहासं करिष्यन्ति। अतः तत्तत्त्वम् आवश्यकं तस्मिन् पदे वा तस्मिन् वाक्ये यद्भवति काव्यम्। ध्वनिकारोऽपि तथैव वक्ति यत् काव्यस्य आत्मा ध्वनिः। तद्ध्वनेः दर्शनं
चक्षुभ्यां न भवति। चक्षुभ्यां दर्शनं तु केवलं वर्णगुम्फनस्य श्लोकस्य भवति दर्शनं, परन्तु श्लोकेन यः अर्थः समायाति तत्र भवति कवेः कर्म प्राधान्यम, तत्रैव भवति कवेः प्रतिभा प्रदर्शनम। कि जब तस्य शब्दस्य केन प्रकारेण विनियोजनं स्यात् येन चमत्कार पूर्ण अर्थस्य परिग्रहणं भवेत्, नो चेत् तत्र काचित् दिव्यता नायास्यति। शब्दः अर्थः इति तु सर्वत्र भवति, सर्वेषां मुखात् शब्दोच्चारणं भवति, सर्वे तदर्थ ज्ञाने समर्थाः भवन्ति, परन्तु तत्र काव्यत्वं न भवति। यतो हि शब्दः वर्तते, अर्थः वर्तते, चारुता नास्ति तत्र। सा चारुता कुत आयाति? शब्द प्रयोगेन, तत्र केन प्रकारेण शब्द प्रयोगो विधेयः। यदा एतत् चिन्तनम् आयातं यत् शब्दानां परस्पर संघटनेन काचित् चारुता आयाति, तदा आचार्य दण्डिनः मतेन रीतिरात्मा काव्यस्य। रीतिः का नाम? पद संघटना रीतिः। पदानां यत् संघटनं तदेव भवति रीतिः। अतेनोक्तं यत् रीतिरेव काव्यम् वा रीतिरात्मा काव्यस्य। अत्र पश्यतु नाम कि तेन दृष्टं यत् पदानां संघटने भवति काचित् विशिष्टता, तदे सा एव विशिष्टता सहृदयानाम् अनुरञ्जनं करोति। तेषामपि चिन्तनं रमणीयमस्ति। यतो हि यदि तेषां सुन्दरतया सुघटिततया तत्र संयोजनं न भवेत्, तदा अनुभूयमान अर्थे कापि चारुता न समायास्यति। अचारुतायाः अभावे काव्यत्वं कथम्? यदा वक्रोक्तिकारः समायातः, तो वक्रोक्तिकारेण उक्तं जानन्ति भवन्तः यत् वक्रोक्तिः काव्य जीवितम्, अर्थात वक्रोक्ति एव काव्यस्य जीवनं, काव्यस्य आत्मा भवति। तत्र किं वक्रोक्ति नाम यः अलङ्कारः वर्तते, किं तस्यैव अलङ्कारस्य काव्यता भवति। तो जानन्तु नाम ध्येयो यः अलङ्कारः वर्तते, यस्य अलङ्कारस्य पठनं पाठनं कुर्मो वयं, स अलङ्कारः आचार्य कुन्तकस्य अभिमतो नास्ति, अपितु वक्रोक्ति माध्यमेन तस्य कथनस्य तात्पर्यं किमप्यन्यदेव अस्ति। स किं लिखति? वक्रोक्तिः वैदग्ध्यभङ्गी भणिति ऋष्यते। वैदग्ध्यभङ्गी भणिति, वैदग्ध्यं किं नाम? तो विदग्धतायाः भावः वैदग्ध्यं। विदग्धः कः? तो विदग्धः चतुरः। चतुरः कः? तो यः काव्यलेखने चतुरः, पद प्रयोगे चतुरः। प्रयोगेन प्रकारेण कीदृशमर्थम् अभिव्यनक्ति। अर्थात एकस्यैव पदस्य यदि भिन्न प्रकारेण संयोजनं स्यात्, तदा आगामिन्यर्थे शब्दात् प्राप्तव्ये अर्थे काचित् नवीनैव चारुता समायाति इति यः जानाति स एव तदनुगुणं काव्यपद प्रयोगं करोति।
यदि तद ज्ञानमेव नास्ति तर्हि कथम तदनुकूल शब्द प्रयोगो भवेत्। अतः स वदति यत् वक्रोक्ति एव काव्यम, कि यदि भवतः कथने भवतः काचित् वक्रोक्ति नास्ति, काचित् भंगी भणिति नास्ति, काचित् विदग्धता नास्ति, तर्हि कथम भवितुमर्हति काव्यम वा काव्यता कथम समायातुमर्हति। यदि कश्चित् वदति सूर्यः उदेति तब गृहे पुत्रो जातः, शब्दस्तु अत्रापि अस्ति, अर्थस्तु अत्र, परञ्चैतत् काव्यम नास्ति, कथन नास्ति काव्यम। तब वक्रोक्ति ही, वक्रोक्ति ही किं नाम? वैदग्ध्य भंगी बनिति, कि वैदग्ध्यम नास्ति। तदा पुनः चिंतयामो वयं यत् किं नाम वैदग्ध्यम। तो विदग्धता का नाम विदग्धता, हिंदी भाषायां चतुराई, तो का नाम चतुराई? किम पद प्रयोगेन केवलम शब्दस्य योजने चातुर्यम तदेव, यदि तदेव कि संघटना एव रीति ही अरीतिरेव तर्हि पुनः तेनैव उक्तं यत् वैदर्भी नाम तत्र समेषां गुणानां तदनुकूल तात्कालिकं ये 10 गुणाः आसन् तेषां समेषां गुणानां समाहारो भवितुमर्हति वैदर्भ्याम्। अन्यत्र गौड्यां समेषां गुणानां प्रयोगो न भवितुमर्हति। तो यदि समेषां प्रयोगो न भवितुमर्हति, एकत्र समेषां प्रयोगो भवितुमर्हति, तर्हि पुनः रीत्योर्मध्ये वा रीतीनां मध्ये पृथक्ता समायाता। यदा पृथक्ता समायाता तर्हि पुनः रीतिरात्मा काव्यस्य कथम्। यतो हि एक भवति, एक भवितुमर्हति, पृथक्ता समायाता, यत् एकस्यां गुणानां समाहारो भवति, एकस्यां रीत्यां गुणानां प्रयोगो न भवितुमर्हति। रीतिः वर्तते काव्यस्यात्मा, तर्हि आत्मा पृथक् पृथक्, एकत्र समेषां गुणानां व्यवहारः, एकत्र अर्धगुणानां व्यवहारः, तर्हि तु आत्मनि एव भिन्नत्वं समायातम्। अतएव अग्रे ये पुनः आचार्याः आगताः तेषां मनसि नवीनं तत्त्वम् उत्पन्नं जातम्। किं नाम नवीनं तत्त्वं जातं तेन? ततः औचित्य विचारचर्चाकारो वदति यत् औचित्यं सम्यक् अस्ति, औचित्यमेव स्थिरं काव्यस्य जीवितं, कि भवतु नाम गुणाः, भवतु नाम अलङ्काराः, भवतु नाम रीतयः, परन्तु तेषां समेषाम् औचित्येन प्रयोगस्य आवश्यकता वर्तते। यत् कस्य चिन्तनीयम्। आचार्य क्षेमेन्द्रेण औचित्य प्रदर्शन प्रसंग तद वस्तुतः चिंतनीयमस्ति, कि औचित्यं कि यदि मुखे अत्र वर्तते, मन्ये यदि ऐसा अत्र नासिका भवेत् भवितुमर्हति। औचित्यं स्थान यत् नासिका इति औचित्यं केन स्थापितम्? पूर्व में उक्तं चिरकालात् वृद्धानां प्रयोगात् आर्य प्रयोग दर्शनात् व्यवहार सर्वं सिद्धमस्ति। तो यथा
पूर्वतः एव निर्धारितमस्ति अस्माकं मनसि यत् नासिका अत्र भवति, अधरः अत्र भवति, रसना मध्ये भवति, तदा यदि कस्यचित् नासिका स्थाने न भवेत् तर्हि स उपहसनीयतां गच्छेत्। तथैव शब्दप्रयोगेऽपि कवीनां मार्गदर्शनात्, कवीनां काव्यदर्शनात्, चिरकालात् तस्य अनुभवात् आचार्यैः सुसिद्धमिदं यत् कदा कुत्र कः शब्दः केन प्रकारेण कया शक्त्या कम् अर्थं बोधयति। यदा तदर्थस्यावबोधो भवति सज्जनानां चेतसि तदा जायते तेषां मनसि आनन्दानुभूतिः। तदैव भवति तत्र काव्यता, अन्यथा काव्यता न भवति। तेषां समेषां पूर्वतनीयानां तत्त्वमादाय आचार्य मम्मटेन यदा परिभाषा कृता यत् शब्दार्थौ तददोषो शब्दार्थौ सगुणावर्ण कृति पुनः क्वापि, कि शब्दार्थौ एव काव्यम, यतो हि अस्माकम् अग्रे शब्दार्थमपहाय किमप्यन्यत् नास्ति। तत्रापि शब्दः दृग्गतः वर्तते, पूर्वतः समुपस्थितः भवति, परन्तु तस्मिन्नर्थे तेन शब्देन प्रतिबोधिते अर्थेऽपि प्रीतिरावश्यकी। यदि अर्थस्य ग्रहणं न करोमि, यत् अस्माकं पुरतस्तु शब्द एव अस्ति अतः शब्देव काव्यं, परन्तु इत्थं यदि स्यात् तर्हि यस्य शब्दस्य अर्थेन परिचितो नास्मि तस्मादपि शब्दात् आनन्दानुभूतिरभविष्यत्, परन्तु एतादृशी स्थितिर्न भवति कि वयं यस्य शब्दस्य अर्थं ज्ञातुं समर्थाः तस्यैव काव्यस्य तस्यैव शब्दस्य अर्थं ज्ञात्वा आनन्दानुभूतिं करोमि। यस्य शब्दस्य अर्थपरिज्ञाने एव बाधा अस्ति तस्मात् शब्दात् आनन्दानुभूतिर्नैव जायते। अतः शब्दार्थौ आचार्य मम्मटेन स्पष्टं दोषः न स्यात्, यतो हि पूर्वमपि दृष्टमासीत् शब्दार्थौ काव्यम् इति तु पूर्वतः एव समायाति। सौन्दर्यम् अलङ्कारः यदा आयातः तदा उक्तं यत् स्वदोषगुणदाना हानादानाभ्यां कि दोषानाम् अपसारणेन सौन्दर्यं भवति, गुणानाम् आदानेन भवति। अतः आचार्य मम्मटेन कृतं यत् अदोषौ असगुणौ अर्थात दोषरहितौ शब्दार्थौ गुणसहितौ शब्दार्थौ। अलंकारस्य या सत्ता वर्तते सा सत्ता आचार्य मम्मट धिया तत्र वैकल्पिक रूपेण वर्तते। अस्ति चेत् बलम्, नास्ति चेत् काव्यत्वहानिर्नास्ति। अलंकारः न भवेत् इति पक्षः नास्ति आचार्य मम्मटस्य, अपितु तन्मतमस्ति यत् यदि कदाचित् कस्मिंश्चित् स्थाने कस्मिंश्चित् पद्ये दोषाभावो वर्तते, गुणस्य सत्ता वर्तते, परन्तु स्पष्टतया स्फुटतया अलंकार प्रतीतिर् न भवति, तर्हि तत्र अलंकार वियोगात् काव्यत्व हानिर्नैव भवितुमर्हति। यदि कश्चित् वदति यत् अलंकारस्य सत्ता तु स्यादेव येन केनापि प्रकारेण, तर्हि तेषां कृते ध्वन्यात्मके काव्ये अलंकारस्य सत्ता पठनीया वर्तते, यत् अलंकारस्य सत्ता कीदृशी भवितुमर्हति। केवलम् अलंकारस्य आधानमात्रेण अलंकारत्वं न भवति।
स्फुट अलङ्कारः स्फुट अलङ्कारः कदा भविष्यति मन्ये यदि कश्चित् जनः दुरात्मा वर्तते लोके निन्दितः वर्तते कुत्सित कर्म प्रवृत्तो वर्तते स यदि मार्गे हीरक निर्मित कंठमालां धृत्वा स्वर्णमुकुटं धृत्वा प्रचलति तर्हि किं जनाः तस्य प्रशंसां कुर्वन्ति नैव तत् स अलङ्कारः तत्र अलङ्कारत्वेन स्थितोपि अलङ्कारत्वं नार्हति अर्थात अलङ्कारस्य केवलं दर्शनमेव अलङ्कारत्वं नार्हति अत्र औचित्य विचार चर्चाकारस्य मतं नियम भवति यत् अलङ्कारस्य औचित्यम् अस्ति नास्ति वा इत्यपि चिन्तनीयम् यदि अलङ्कारस्य तर्हि व्यर्थमेव अलङ्कारधारणम् अतएव ध्वन्यालोकारेण लिखितमस्ति कि रसाक्षिप्ततया यस्य बन्धः शक्यक्रियो भवेत् अपृथक् जन्म निर्वर्त्यः सोऽलङ्कारो ध्वनुवतः रसाक्षिप्ततया यदि अलङ्कारः दृश्यते तर्हि अलङ्कारस्य अलङ्कारता वर्तते अन्यथा नास्ति रसाक्षिप्ततया किम् इति पुनः अग्रे पश्यामः इदानीम् आचार्य विश्वनाथः यदा समायातः तेनोक्तं यत् वाक्यं रसात्मकं काव्यम् अर्थात् रसात्मकं यद् वाक्यं जस्मिन् वाक्ये रसः आत्मा रूपेण तिष्ठति तदेव वाक्यं काव्यम् रसो वै सः रसं लब्ध्वा ह्यानन्दी औपनिषत् वाक्येन सुस्पष्टमस्ति यत् रसो नाम आनन्द आनन्दानुभूतिर्जायते यस्माद् वाक्यात् तत्र काव्यता भवति यद्यपि अस्मिन् मते बहवः आचार्याः सन्ति ये तत्र विखण्डनं कुर्वन्ति चिन्तयन्ति विवेचयन्ति तत्तु पृथक् वार्ता वर्तते परन्तु मूलरूपेण यदि पश्यामः तत् सोऽपि सत्यमेव वदति यद् यावत् रसः वर्तते काव्यस्य आत्मा शब्दार्थौ वर्तते तावत् शरीरं तो यदि शरीरमस्ति आत्मा नास्ति तर्हि तस्य शरीरस्य किं भवितुमर्हति स जीवितमानवो नास्ति अपितु मृतशवो वर्तते तथैव काव्ये यदि रसः नास्ति तर्हि तस्य ग्रहणं काव्यरूपेण कथं भवेत् इति सहृदयानां चिन्ता वा सहृदयैः चिन्तनीयं न भवितुमर्हति स रसः कथमायाति केन प्रकारेण आयाति इत्यपि चिन्तनीयं वर्तते कि रसो नाम जः आनन्दः त किं यदाहम् अग्रे लिखितं पश्यामि यत् वागर्थाभिसंपृक्तौ वागर्थप्रतिपत्तये अत्र क्वचित् रसः लिखितमस्ति किं रसः लिखितं नास्ति रसो नाम जः द्रवः इदानीं बाह्यभूमौ प्राप्यते तस्यापि दर्शनं नास्ति तर्हि पुनः कथं वदामि यदत्र रसः रसो नाम आनन्दः आनन्दस्तु तत्र लिखितं नास्ति शब्दं पठित्वा तस्य अर्थं जानामि अत्र आचार्य आनन्दवर्धनस्य जनमतं तन महत्वं रक्षति कि शब्दे भवति काचित् ध्वनिः जा ध्वनिः तत्
अर्थस्य ग्रहणं करोति स अर्थः यदा मदीयानुभूतौ समायाति अतस्य अर्थस्य रमणीयता यदा दर्शनीया भवति यदा मनो आह्लादकता तत्र समायाति नाम चेतसी जायते काचित् प्रीतिः जायते कश्चित् आनन्दः। अतः शब्दे जब ध्वनि नामकं तत्त्वमस्ति तद् ध्वनिरेव काव्यम्। अतएव तेन उक्तमस्ति यत् काव्यस्यात्मा ध्वनि। यतो हि रसग्रहणं ध्वनिं विना न भवितुमर्हति, केवलं पददर्शनेन न भवितुमर्हति। अतः ध्वनिरपि महत्त्वमस्ति। यदा अन्ते समायातोऽयम् आचार्यः पंडितराज जगन्नाथः तदा तेन उक्तमस्ति यत् रमणीयार्थप्रतिपादकः शब्दः काव्यम्, तस्य विशेष्यदलं शब्दः काव्यम्। आचार्यः शब्दमेव काव्यरूपेण स्वीकरोति, परन्तु अर्थं न त्यजति। स वदति समेषां शब्दानां काव्यत्वं नास्ति, अपितु यः शब्दः रमणीयार्थ प्रतिपादने समर्थः तस्यैव शब्दस्य काव्यता भवितुमर्हति, अन्येषां शब्दानां काव्यत्वं न भवति। अर्थे रमणीयता इति विशेषण प्रयोगो विहितः आचार्य जगन्नाथेन। कथं? तो यत्र यत्र शब्दः वर्तते तत्र तत्र अर्थस्तु वर्तते एव। अतः यदि शब्दः काव्यं तर्हि स शब्दः सामान्यार्थावबोधकस्तु अस्ति एव, अर्थः अस्ति एव, शब्दः अस्ति एव, तर्हि समेषां काव्यता भविष्यति। परन्तु तथा तो न भवितुमर्हति। कवीनां भवति किमपि विशिष्टम्, अतएव लिखितं तेन रमणीयार्थः, अर्थात् तस्मिन् अर्थे सौन्दर्य विशिष्ट तादृशस्य सौन्दर्य विशिष्ट अर्थस्य प्रतिपादने समर्थः यः शब्दः तस्मिन् शब्दे वर्तते काव्यता। एतेन संसूच्यते यत् तस्मिन् शब्द प्रयोगे कवेः या प्रतिभा सा कार्यं करोति, अन्यथा सर्वे जनाः तादृश शब्दस्य प्रयोगे समर्थाः न भवन्ति। यदि सर्वे तथा भवन्तु तथा किन्नाम काव्यम् अकिन्नाम अकाव्यम्, वा को नाम कविः अको नाम सहृदयः को नाम अकविः, समेषां शब्दस्य काव्यता स्यात्, परन्तु तथा न भवति। एतावत्पर्यन्तं यथा पश्यामो वयं यत् एतेषाम् आचार्याणां या परिभाषा वर्तते सा परिभाषा तु भवतु नाम पृथक् पृथक्, परन्तु काव्यत्वं नाम यत् तत्त्वं तत्तु सर्वत्र एकमेव। किं किं सहृदयानां मनोरञ्जनं, लोकानुरञ्जनं? यदि सहृदयानाम् अनुरञ्जनं तर्हि सहृदय भेदात् काव्य भेदो भवितुमर्हति। यतो हि वर्तमान कालिक समाजस्यावलोकनेन कश्चिदपि ज्ञातुं पारयति, ज्ञातुं शक्नोति यत् समाजे सहृदये स्वपि पाठक्यमस्ति। तदा सहृदयाधारेण काव्यस्य विभेदनं स्यात्। परन्तु इदानीं यावत् जे अस्माकम् आचार्याः आचार्याणां मतेन काव्यस्य आत्मा रूपो यः ध्वनिः वा यत्र
व्यंजन व्यापारः ताम अधिकृत्य ध्वनिम अधिकृत्य व्यंग्यम अधिकृत्य वा काव्यस्य भेदो विहितः तेनैव उत्तम मध्यम अधम इति त्रयो भेदाः विधीयन्ते। आचार्य जगन्नाथेन उत्तमोत्तम उत्तम मध्यम अधम इति कृत्वा चत्वारो भेदाः प्रदर्शिताः। यत्र व्यङ्ग्यस्य सर्वोत्तमा स्थितिः भवति तत्र उत्तमं काव्यं, यत्र व्यङ्ग्यस्य वाच्यस्य च सामान्यत्वं भवति, उभयोः तुलना समानरूपेण भवति, वा वाच्यस्य चमत्कारापेक्षया व्यङ्ग्यस्य चमत्कारः अधः गच्छति, मध्यम काव्यं भवति। यत्र व्यङ्ग्यस्य चमत्कारः वाच्यचमत्कारापेक्षया अतिन्यूनतां याति, अतिन्यूनताम् अगणनीयतां जाति, तत्र अधमत्वं भवति। एवं क्रमेण भेदत्रयं परिगणितमस्ति। परन्तु इदानीं भेदपरिगणनां न करोमि। इदानीं तु केवलं काव्यस्वरूपं विचारयामि। मत्कथनानुसारं वा मच्चिन्तनानुसारं कि समेषाम् आचार्याणां पंक्तिः भिन्ना भिन्ना वर्तते, परन्तु तत्त्वं समेषाम् एकैव। कि यदा शब्दार्थौ काव्यम् उक्तं तत्रापि उक्तं यत् केवलं रूपकादि अलङ्काराः पृथक् भवन्ति, सुपां तिङां च व्युत्पत्ति वैशिष्ट्यं भवति तत्र, अन्यथा तद्विना काव्यं न भवति। तद् ज्ञातुं कः समर्थः इति आचार्य आनन्दवर्धनेन ध्वन्यालोके सुस्पष्टं प्रतिपादितं यत् शब्दार्थ शास्त्र ज्ञान मात्रे नैव न विद्यते, वेद्यते स तु काव्यार्थतत्त्वज्ञैरेव केवलम्। यतो हि शब्दानां व्युत्पत्तिं जानन्ति ये, केवलम् इयं प्रकृतिः अयं प्रत्ययः एवं क्रमेण यः जानाति तेषां कृते काव्यत्व दर्शनं न भवति। ते शब्दस्य प्रकृतिं प्रत्ययं भेद जानाति, व्युत्पत्तिं जानाति, परन्तु काव्यत्वं न जानाति। काव्यत्व निर्धारणाय सहृदयानां या भावना वर्तते तस्याः भावनायाः आवश्यकता वर्तते। यावत् पर्यन्तं सा भावना जीविता नास्ति सहृदयानां चेतसि तावत् पर्यन्तं काव्यत्वज्ञानं न भवति। यदुक्तम् आचार्य विश्वनाथेन साहित्यदर्पणे कि सवाभ्यानां रसस्यास्वादनं भवेत् निर्वासनास्तु रङ्गान्तः काष्ठकुड्यास्मसन्निभाः। ते काष्ठकुड्यास्मनिभाः भवन्ति यदि निर्वासनाः सन्ति। अतः पश्यन्तु नाम वक्रोक्तिरेव काव्यं, तत्रापि जा वैदग्ध्य भंगी भणिते भवति, शब्दे जत् भवति, स्पन्दनात्मिका काचित् शक्तिरस्ति तत्र, तस्यैव काव्यता भवति, न तु अलङ्कारमात्रस्य। यदा रीतिरात्मा समायाता तदा रीतिः भवति पदसंघटनम्, किन्तु संघटनम काव्यम नास्ति। अर्थात संघटन मात्रम काव्यम नास्ति, संघटनेन जत् कापि चारुता आयाति तथाविध संघटनेन अनुभूयमाने अर्थे जा चारुता समायाति तया चारुतया काव्यत्व निर्धारणं भवति। तस्य आधारः तेन चिन्तितं यत् संघटनया तच्चमत्कारः आयाति, अर्थात् तन्मतेपि तदेव काव्यत्वं। यदा ध्वन्यालोककारः समायातः तदा ध्वनिः काव्यं। ध्वनिः तदेव कि शब्दे भवति काचित् शक्तिः लावण्यमिव।
परंतु तल्लावण्यम विविध प्रकारेण भवितुमर्हति कि दोषस्यापसारणादपि गुणस्याधानादपि संघटनयापि अलंकार प्रयोगेनापि शब्द वैचित्र्येनापि शब्द स्पंदनम तो आवश्यकमस्ति। सर्वत्र शब्दे भवति किंचित स्पंदनम जब ध्वनि नामना व्यपदिश्यते। भेदस्तु पृथक पृथक पुनः रसध्वनि अलंकार ध्वनि वस्तुध्वनि इति तो अन्या वार्ता वर्तते, परंतु चमत्कृत्याधायक जत् तत्वं तदेव भवति काव्यम। तत् काव्यम एव जनैः लोकैः सहृदयैः वंदनीयम्। अन्यथा न केवलं रीतिः वंदनीया, न केवलं वक्रोक्तिः वंदनीया, न केवलं शब्दः वंदनीयः, न केवलं अर्थः वंदनीयः, अपितु जेन केनापि प्रकारेण जस्मिन् शब्दे शब्दार्थे जस्मिन् सहृदयानुरंजकता आयाति तद्भवति काव्यम, तत्रैव भवति काव्यत्वम्। यद्यपि आधुनिकाचार्यैः प्राचीनाचार्याणां यत् चिन्तनमासीत् तेषां चिन्तनानां किमपि नवीनं तत्त्वं तेन उपस्थापितम्। आचार्य त्रिपाठी महोदयानां कथनमस्ति लोकानुरञ्जनं काव्यं, माननीयानां राधावल्लभ त्रिपाठी महोदयानां ते वदन्ति यत् सहृदयानुरञ्जनं लोकानुरञ्जनं काव्यं, पुनः लोकानां भेदं करोति अग्रे गच्छन्ति। अनुरञ्जनं तु अस्ति एव निश्चितं, तदेव वदति पंडितराज जगन्नाथः स्वकीय काव्य परिभाषायां रमणीयता। जतो ही रमणीयता च लोकोत्तर आह्लाद जनक ज्ञान गोचरता, लोकोत्तरत्वं च आह्लादकारत्वापर पर्यायोनुभव साक्षिको जाति विशेषः। तत्र कारणं तेन लिखितं जस्याः चमत्कृतेः वार्ताम् उपस्थापयामि। वक्रोक्त्या भवेत्, औचित्य संघटनया भवेत्, जेन केनापि प्रकारेण भवेत्, परन्तु तत् कथं परिचेतुं शक्यते? यत् अस्मिन् शब्दे अस्मिन् काव्ये अस्मिन् सा चारुता वर्तते इति केन प्रकारेण ज्ञातुं शक्यते केनचित्? अहं कथं ज्ञातुं शक्नोमि यत् अस्मिन् चारुता वर्तते? तत्र पंडितराजा वदति कारणं च तदवच्छिन्ने भावना विशेषः पुनः पुनः अनुसंधानात्मा। पुनः पुनः अनुसंधानात्मिका जा भावना, सा भावना यत्र जागर्ति, जस्य शब्दस्य दर्शनेन जस्य पदस्यावलोकनेन सहृदयानां चेतसि सा भावना जागरिता भवति, तस्यैव पदस्य तस्यैव शब्दस्य काव्यता भवति, अन्यथा अन्यस्य न भवति। त एवं क्रमेण यदि समेषाम् आचार्याणां तत्त्वावलोकनं कुर्मः तर्हि एतदेव आयाति कि यत् शब्दे अस्ति ध्वनिः, ध्वन्यात्मक शक्तिः, तया शक्त्या सम्पन्नः यः शब्दः, जया शक्त्या सहृदयानां जायते आनन्दान्, तादृशो यः शब्दः तस्यैव काव्यता भवति। शब्दपदेन शब्दार्थयोः ग्रहणं कर्तव्यं। यतो हि मया पूर्वमेव उक्तं यत् अर्थं विना शब्दस्य सत्ता नास्ति। कस्यचिदस्य अर्थस्य बोधायैव शब्दानां प्रवृत्तिर्जायते, अन्यथा निरर्थकः शब्दः नास्ति। अतः शब्दार्थौ काव्यम् इति आचार्यमम्मटेन यदुक्तं तत्तु सत्यमेव अस्ति। यतो हि अर्थं विना शब्दस्य काव्यता स्वीकर्तुं न शक्यते। यथा पंडितराजेनापि
रमणीयार्थत्वेन तत्प्रदर्शितम्। तत्र काव्यत्वं जन्नाम जत स्पन्दनं नाम सहृदयानां चेतसि आनन्दजनकत्वं नाम अत्तां शक्तिम् उत्पादयति जह शब्दः। यतो हि सहृदयानां चेतसि भावना तु वर्तते, परन्तु भावना सा सर्वदा जागरिता नास्ति। यदि सर्वदा जागरिता स्यात् तर्हि तु काव्यम् अनवलोक्यैव, काव्यम् अदृष्ट्वैव तथा विधानुभूतिः स्यात्, परन्तु तथा न भवति। सा भावना जा वर्तते चेतसि तां भावनां जागरयति जा शब्दावली। जौ शब्दार्थौ तयोः शब्दार्थयोः भवति काव्यत्वम्। अन्यथा एवं प्रकारेण चिन्तयन्तु भवन्तः शरीररूपेण शब्दार्थौ काव्यम्, आत्मारूपेण ध्वनिः काव्यं, वा जः वदति रसः काव्यं, जः वदति वक्रोक्तिः काव्यं। तेषां समेषां तत्त्वम् एकमेव, यत् शब्दार्थयोः काचित् अभिनवा शक्तिरस्ति, जा शक्तिः सहृदयानां मनोरञ्जनं करोति। तदेव यदा सहृदयानां मनोरञ्जनं करोति तदा काव्यत्वम् उपयाति, अन्यथा काव्यत्वं नोपयाति। एवं क्रमेण एवं पद विनियोगे एवं पद निर्धारणे ये चतुराः भवन्ति, ये विदग्धाः भवन्ति, ते भवन्ति कवयः। तेषु अपि ये प्रतिष्ठिताः भवन्ति, ते भवन्ति महाकवयः। अतएव स्पष्टमुक्तम् आचार्यानन्दवर्धनेन यत्नतः प्रत्यभिज्ञेयौ तौ शब्दार्थौ महाकवयः। महाकवीनां वाणीषु सा सरस्वती वसति, जा सरस्वती कवेः प्रतिभां प्रस्फुटीकरोति, कवेः प्रतिभां प्रस्तौति। अतः यदा यदा काव्यस्य चिन्तनं करोमि, काव्यस्य स्वरूपविचारं करोमि, तदा परिभाषा तु भिन्ना भिन्ना समायाति अस्माकं पुरतः, परन्तु तत्त्वतः परिज्ञानेन सर्वत्र एकमेव तत्त्वं परिलक्षितं भवति। तत्तत्त्वपरिज्ञानेनैव काव्यत्वनिर्धारणं भवितुमर्हति। यदि एकस्य पक्षस्य ग्रहणं कृत्वा अन्यस्य पक्षस्य खण्डनार्थम् उपायचिन्तनं कुर्मो वयं, तदा केवलं स्वकीय वाक्चातुरीमेव प्रदर्शयामः, न तु तत्त्वालोचनं प्रदर्शयामः। यतो हि पूर्वाग्रहग्रस्ततया कस्यापि वस्तुनः कस्यापि तत्त्वस्य सम्यक् विचारो न भवितुमर्हति। सम्यक् त्याज्या एव। पूर्वाग्रहग्रस्तता कदापि न धारणीया। यदि स्वस्थ मनसा एतेषां स्वरूपं पश्यामः, तदा पश्यामः यत् स्वरूपेण नाम्ना परिभाषया पृथक् पृथक् भवन्तु नाम, परन्तु सर्वत्र जा व्यञ्जनात्मिका शक्तिः, जा ध्वनिः, जा शक्तिः सहृदयानां चेतसि उत्पादयति, तस्य भवति काव्यत्वम्। तद्वर्तते कुत्र? तस्मिन् अर्थे। अर्थः प्रतिपादितः केन? शब्देन। अतः आयाति शब्देन। अतः काव्यं, यतो हि तेन साचारु अर्थस्य प्रतिपादकत्वात् शब्दे तेन प्रतिपादितम्, अतः शब्दः काव्यम् इति सत्यमस्ति। आचार्य मम्मटेन यदुक्तं शब्दार्थौ काव्यं, तस्पष्टमुक्तं कि यदा अर्थस्य व्यञ्जना भवति तदा शब्दस्य सहकारिता भवति, यदा शब्दस्य व्यञ्जना भवति तदा अर्थस्य सहकारिता भवति। उभयोः सामञ्जस्यं भवति, अतः शब्दार्थयोः काव्यत्वमपि सत्यम्।
आचार्य आनंद ध्वनि काव्यम तदपि सत्यम जतो हि ध्वनिं विना रसस्य परिग्रहणं न भवितुमर्हति रसः काव्यस्यात्मा विना काव्यं न भवितुमर्हति ध्वनिं विना रस परिग्रहणं न भवितुमर्हति अतः ध्वनि रसयोर्मध्ये जदेकीकरणं तत्र तेन ध्वनि काव्यस्यात्मा वर्तते इत्यपि सत्यं वाक्यं रसात्मकं काव्यं रसः आत्मा वर्तते इति तु सर्वे जानन्ति एव यतो हि औपनिषदिक वाक्यमपि पंडित राजशेखरेणापि उक्तं यत् रसादेष्टात्मा तेन प्रमाणितमस्ति अतः तत्रापि सत्यं वैदग्ध्य भंगी भनिति रुच्यते आचार्य कुंतकः तत्रापि सत्यता अस्ति यत् वैदग्ध्य भंगी भनिति काव्यता वर्तते न तु वक्रोक्ति नाम तेन पृथक् कृतम् भंगी भनिति जास्ति सा तेन वक्रोक्त्या निरूपितम् यतो हि सामान्यतया न वदतु कवयो ये भवन्ति ते किंचित् पृथक्तया वदन्ति यथा कालिदासः वदति शकुन्तला स्वरूप चित्रणे अनाघ्रातं पुष्पम् शकुन्तलायाः स्वरूपं पुष्पं तु नास्ति इति सर्वे जानन्ति यतो हि मानवस्वरूपा सा तर्हि पुष्पं कथं भवितुमर्हति परन्तु कालिदासः वदति अनाघातं पुष्पं तदा पुष्पे जत् सौन्दर्यं पुष्पे जल मृदुत्वं पुष्पे जल्लावण्यं तस्लावण्यस्याधानं भवति शकुन्तलायाः शरीरे तस्याः शकुन्तलायाः शरीरगत जत लावण्यं तल्लावण्यस्य दर्शनं भवति अनाघ्रातं पुष्पं पदेन ऐसा अभवत वक्रोक्तिः जतो हि यदि सामान्यतया अभिधायां वदेत् यत् शकुन्तला सुंदरी आसीत् तर्हि तल्लावण्यं नागच्छतुमर्हति न भवितुमर्हति सहृदयानां तथाविध मनोरञ्जनं न भवितुमर्हति अतः अनेन क्रमेण यदा याति कविः सामान्य मार्गमपहाय यदा व्यञ्जना मार्गस्य आश्रयणं करोति तदा भवति वक्रोक्तिः तदैव वक्रोक्तिरपि सत्यम् औचित्यमपि सत्यं यतो हि रसस्य प्रयोगः यदि समुचितो न भवेत् तर्हि कथम् औचित्यं स्यात् मन्ये भ्राता भगिनी रक्षाबन्धनम् आयाति इदानीम् उभयोः प्रीतिः प्रदर्शिता भवति उभयोः आलिङ्गनं भवति परन्तु तदालिङ्गनं यदि कश्चित् वदेत् यत् नायक नायिकावदालिङ्गनम् अस्ति किं तत्र औचित्यं भवितुमर्हति नास्ति यदि स्नेहः वर्तते परन्तु स्नेहेऽपि भेदः तद्भेदस्य अवलोकनम् औचित्येन भवितुमर्हति यावत् औचित्यपूर्ण विवेचनं न स्यात् यावत् औचित्यं न स्यात् तावत् पर्यन्तं कदापि काव्यत्व ज्ञानं न भवितुमर्हति अतः औचित्य विचार चर्चाकारस्यापि सत्यता एव वर्तते तदेव वक्ति तत् सर्वे वदन्ति परन्तु भिन्न भिन्न दिशा अतः वदामि यत् समेषाम् आचार्याणां पंक्तिर्भिन्ना परन्तु तत्त्वं समेषाम् एकमेव कि जस्मिन् पदे जस्मिन् वाक्ये जस्मिन् शब्दार्थे तत्स्पन्दनम् अस्ति येन शब्द दर्शन मात्रेण शब्द श्रवण मात्रेण सहृदयानां चेतसी काचित् भावना स्फुरति स्वयमेव सा भावना यदि आनंदात्मिका अस्ति कि अहो कीदृशं लावण्यम् एषा भावना यदा जागरति तदा तस्य शब्दस्य तस्य शब्दार्थस्य स्वयमेव काव्यता भवति तदेव भवति काव्यम् भवतु नाम तत् अग्रे गत्वा यदि काव्य भेदं पश्यामः तर्हि तो मया उक्तं यत् ध्वनिमाश्रित्य वा व्यङ्ग्यमाश्रित्य त्रयो भेदाः भवन्ति यद्यपि तेषां यदि उदाहरणं स्यात् तर्हि समयस्य आधिक्यं भविष्यति
अतः द्वितीयं पक्षं पश्यामि यत् स्वरूपमाध्यमेन तस्य वदनदर्शनेन पार्थक्यं भवति, भेदाः भवन्ति। कि यथा बीजत्वं वीक्ष्य आत्मानं वीक्ष्य शरीरं भिन्नं भिन्नम् अस्ति, परन्तु तत्र जन्मानवत्वं प्राणत्वं यदस्ति तदेक एव सर्वत्र वर्तते। तत्र ध्वनिरूपेण वा वक्रोक्तिरूपेण वा औचित्यरूपेण इति तु यत् प्रदर्शितं, स्वरूपेण यथा कश्चित् जनः लघु भवति, कश्चित् जनो बृहत् भवति, कश्चित् जनो खञ्जः भवति, कश्चित् जनो कानः भवति इत्यादि भेदो भवति, तथापि काव्यस्य भेदं कर्तुं शक्यते, वाग्भेदो भवति। तत्र सर्वप्रथमं रूपद्वयं, दृश्यकाव्यं श्रव्यकाव्यं। श्रव्यकाव्यस्य केवलं श्रवणं भवति, न दर्शनं, परन्तु दृश्यकाव्यस्य श्रवणमपि भवति, तस्य दर्शनमपि भवति। यतो हि यथा लिखितमस्ति तथा अभिनयः प्रदर्श्यते नटैः। श्रव्य दृश्य इति भेदद्वयं। यदि दृश्यस्य पक्षे गच्छामः तदा नाटकमथ प्रकरणं भानव्यायोग समपकारनिमाः इहा मृगं के विच्छ प्रहसनमिति रूपकाणि 10 इति 10 भेदाः सन्ति रूपकस्य। ततः परम् उपरूपकमप्यस्ति, नाटिका अप्यस्ति, बहवो भेदाः तत्र वर्तन्ते। इतः परं यदा श्रव्यपक्षे आगच्छामि श्रव्ये पद्यकाव्यं गद्यकाव्यं च इति भेदद्वयं भवति। गद्यकाव्ये गद्यपद्योर्मध्ये किमन्तरं वृत्तविहीनत्वं गद्यत्वं। यत्र वृत्तस्य प्रधानता न भवति, यत्र वृत्तबन्धनात् मुक्तो भवति कविः, वृत्तबन्धनं विनैव पदसन्तानं तनोति तद्गद्यं। तस्य भेदद्वयं प्रतीयते। इदानीं यावत् गद्य आख्यायिका कथारूपेण, ततः इदानीं वर्तमानकाले तस्य बहवो भेदाः प्रकल्पिताः सन्ति। सामान्यतया उपन्यासस्य यद् रूपं तदपि गद्यस्य प्रभेदो वर्तते। इदानीं बहवो लेखकाः चिन्तकाः विचार्यन्ते यत्र गद्यभेदे प्रथमं तु आख्यायिका कथारूपेण भेदद्वयमेव आसीत्। मन्ये उपन्यासस्यापि ग्रहणं तत्र भवेत् आख्यायिका बलेन वा जनकेन, यथा दशकुमारचरितं वा शिवराजविजयं। ततो इदानीं कतिचन आचार्याः सन्ति, कतिचन चिन्तकाः सन्ति, ये गद्यस्य भूयांशो भेदाः प्रदर्शयन्ति। मने तादृशी संख्या तेन कृता गद्यस्य यत् तेषां गणनापि कदापि भवितुमर्हति वा अगणनीयत्वं यास्यति इति न जाने। परन्तु मत्कथनमस्ति वा मद्विचारो वर्तते यत् आचार्याणां या पद्धतिरस्ति तस्याः पद्धतेः पालनं भवेत्। तस्याः पद्धतेः उत्क्रमणेन साहित्यस्य कदापि कल्याणं न भवति। यतो हि शास्त्रस्य कश्चन मार्गः निर्धारितो वर्तते, तेनैव मार्गेण यदा गच्छामः वयं तदैव वयं साहित्यिकाः। यदा काचित् धारा तटयोः सा प्राणदायिनी नदी भवति, यदि सा तटं विभज्य प्रवहति तदा सा विनाशात्मिका एव भवति, यथा इदानीं सर्वत्र वर्तते। अतः गद्य पद्यं पद्ये पद्यकाव्यस्य यदि भेदं पश्यामः तदा सामान्यतया महाकाव्यं
खंडकाव्यं वा खंडकाव्यस्यैव कदाचित् गीतिकाव्यरूपेण ग्रहणं भवति। खंडकाव्यं भवति यस्मिन् कस्यचित् जनस्य चरित्रस्य एकस्य अंशस्य एकस्य भागस्य वर्णनं भवति काव्यात्मकरूपेण। यथा मेघदूतं सापोदयात् सापावसानपर्यन्तं यक्षस्य चित्रणमस्ति। तत्पूर्वं सः कः आसीत्, कुत्र वसति स्म, किं करोति स्म इत्यादि न। सापावसाने किम् अभवत् इत्यपि चिन्तितं नास्ति। अतः एकस्य अंशस्य यदि वर्णनं भवति तदा खण्डकाव्यं। महाकाव्यं पूर्णरूपेण जीवनचित्रणं भवति। महाकाव्ये पूर्णनायकस्य चरित्रवर्णनं भवति। तत्र विशेषरूपेण वर्ण्यवैशिष्ट्यं भवति। केवलं यदि एकः राजा आसीत्, तस्य एका पत्नी आसीत्, तस्य चत्वारः पुत्राः आसन् एवं लिखामश्चेत् तर्हि इतिहासकाव्ययोर्मध्ये अन्तर्लोपः स्यात्। अतः तत्र वर्णनवैशिष्ट्यं भवति। काव्यं सर्गबद्धो महाकाव्यम् इत्यादि परिभाषा साहित्यदर्पणकारेण इत्यादि बहुधा कृतमस्ति। पद्यकाव्यस्य भेदो भवत् महाकाव्यं खण्डकाव्यं। खण्डकाव्ये एव अन्येषामपि भेदानां परिगणना भवितुम् अर्हति। यद्यपि मुक्तकस्य पृथक् गणना क्रियते, यतोहि खण्डकाव्ये महाकाव्ये वा श्लोकानां परस्परं समन्वयो भवति, परस्परं सामञ्जस्यं भवति, परस्परं सापेक्षश्लोको भवति। परन्तु मुक्तकं यद् भवति तत्र परस्परं सापेक्षता नास्ति। एकस्मिन्नेव श्लोके कविः स्वकीयं सर्वं तत्त्वं समुपस्थापयति। तत्र द्वितीयश्लोकस्य अपेक्षा न भवति। अतएव मुक्तरूपेण स स्वार्थम् अभिव्यनक्ति, अतएव स मुक्तकमित्युच्यते। मुक्तकस्य पार्थक्यमस्ति। तृतीयः प्रभेदो वर्तते यत्र गद्यपद्ययोर्मिश्रणं भवति। गद्यपद्यमयं काव्यं चम्पूरित्यभिधीयते। साहित्यदर्पणकारे से परिभाषा वर्तते। अत्र गद्यस्यापि पद्यस्यापि चित्रणं भवति। परन्तु ध्येयमस्ति यत् अत्र गद्येपि कथायाः वृद्धिर्भवति, गद्येनापि कथा सरति, पद्येनापि कथा सरति। केवलं गद्य पद्य मिश्रणेन चम्पूकाव्यं न भवितुमर्हति। यदि केवलं गद्य पद्य काव्यमयत्वेन चम्पूकाव्यस्य आधानं स्यात् तर्हि नीतिकाव्यस्य पार्थक्यं न भवितुमर्हति। यतोहि हितोपदेशादयो ये ग्रन्थाः वर्तन्ते तत्रापि गद्यमस्ति पद्यमस्ति, परन्तु उभयोर्मध्ये अन्तरं ध्येयं यत् नीतिवाक्ये गद्ये यदुच्यते तत् पुश्चरथं पद्यस्य प्रयोगो भवति। पद्ये कथायाः विस्तारो न दृश्यते। तत्र यदि क्वचित् कोणे स्यात् तर्हि भवतु नाम, परन्तु सामान्यतया तत्र गद्ये यत् कथनं तस्य परिपुष्टौ पद्यप्रवृत्तिर्वर्तते। परन्तु चम्पूकाव्ये एतादृशी स्थितिर्न भवति। पद्यकाव्ये चम्पूकाव्ये यथा गद्येन कथा सरति तथैव पद्येनापि सरति। उभयोः समानमहत्त्वं तत्र वर्तते। अत्र गद्यकाव्यस्य पद्यकाव्यस्य एकत्र चित्रणं भवति, एकत्रावलोकनं भवति, एकत्र दर्शनं भवति। अत एव चम्पूकाव्यस्य पार्थक्यमस्ति। एवं क्रमेण गद्यकाव्यं पद्यकाव्यं, गद्य पद्य चम्पू, गद्यस्यापि भेदः पृथक्, पद्यस्यापि भेदः पृथक्। चम्पू एकेव। दृश्यकाव्यं यदस्ति दृश्यकाव्यस्य पृथक्तया तस्य परिगणना भवति। एवं क्रमेण काव्यस्य स्वरूपतया काव्यस्य आत्मतया भेदो वर्तते। तो भेदस्तु चिन्तनीयं पृथक्,
पूर्वं यत् काव्यस्वरूप विचारः जो विषयः अत्र एतेषां लक्षण यथामतिः यथा जानामि यद्यपि भवन्तस्तु बलवत्तराः सन्ति भवतां मध्ये या वा भवताम् अग्रे किमपि नवीनं तत्त्वं किम् उपस्थापयामि परन्तु एतेषाम् आचार्याणां मतमभिलक्ष्य जन मया चिन्तितं जन मया विचारितं वा जन मया ज्ञातं तत्सर्वं भवतां पुरस्तात् उपस्थापितं मया। धन्यवादार्हाः भवन्तः, धन्यवादार्हाश्च अस्य कार्यक्रमस्य संयोजकाः येन समये वक्तुं समयः लब्धोऽहम्। धन्यवादाश्च धन्यवादार्हाः ते ये अत्र समये समये समुपस्थाय काव्यश्रवणं कुर्वन्ति, काव्यश्रवणेन स्वज्ञानवर्धनं कुर्वन्ति। अतः तेषां समेषां हार्दिकम् अभिनन्दनं, हार्दिकं वन्दनं वितरन् स्वकीयां वाचं विरमामि।